ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषी मतसुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवः पिता विराजा मृषभो रयीनामन्तरिक्षं विश्वरूप आविवेश तमर्कैरभ्यर्चन्ति वत्सं ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवानजनयद्ब्रह्मविश्वमिदं जगत् ब्रह्मणः क्षत्रन्निर्मितं ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन्निमे लोका अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठन्ते न कोऽर्हति स्पर्धितुम् ब्रह्मन् देवास्त्रयस्त्रिगुंशद्ब्रह्मन् इन्द्रप्रजापति ब्रह्मनिह विश्वा भूतानि नावीवान्तः समाहिता चतस्र आशाः प्रचरन्त्वग्नय इमन्नो यज्ञन्नयतु प्रजानन् घृतं पिन्वन्नजरगुं सुवीरं ब्रह्म समिद्भवत्याहुतीनाम् ॐ शान्तिः शान्तिः शान्तिः।